Namaste devotees. Lord Hanuman is also called by the name Anjaneya. In this video, let's listen to a very powerful Anjaneya mantra taken from Sri Anjaneya Sahasranama Stotra. By listening to this mantra, negative energies will not come near the devotees. Kirti, that is fame, will be obtained. Scarcity of food will not come in the life of devotees. Wealth will be obtained and mukti will also be obtained. Mukti means moksha. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. And if you are a devotee of Lord Hanuman, comment as Jai Anjaneya. सन्मतिः सद्गतिर्भुक्तिमुक्तिदः कीर्तिदायकः कीर्तिः कीर्तिप्रदश्चैव समुद्रः श्रीप्रदः शिवः। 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 सन्मतिः सद्गतिर्भुक्तिमुक्तिदः कीर्तिदायकः। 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 कीर्तिः कीर्तिप्रदश्चैव समुद्रः श्रीप्रदः शिवः।